ಕೌಶೇಯಪೀತವಸನಾಮರವಿಂದನೇತ್ರಾಂ ಪದ್ಮದ್ವಯಾಭಯವರೋದ್ಯತ ಪದ್ಮಹಸ್ತಾಂ ಉದ್ಯರ್ಚತಾರ್ಕಸದೃಶೀಂ ಪರಮಾಂಕಸಂಸ್ಥಾಂ सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् पवित्रेण विचर्षणिः दासपुनातु मां पुनन्तु मादेव जनाः पुनन्तु मनवोधिया पद्मावती अम्मनवर आयवः ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾಲ್ಗೊಂಡು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ತಾಯಿಯ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗೋಣ. ಪಾಂಚರಾತ್ರ ಆಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳ ಪಠಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನ ಸಂತೋಷಗೊಳಿಸ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು ಸಕಲ ವೇದಗಳ ಪರಮ ಮುಖ್ಯ ವೃತ್ತಿಯ ಅರ್ಥ ಆ ಸ್ವಾಮಿಯೇ ಆಗಿದ್ದಾನೆ. ಅಂತಹ ಸ್ವಾಮಿಯನ್ನ ವೇದ ಪಂಡಿತರು ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾಗಿರ್ತಕ್ಕಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಈ ಉತ್ಸವ ಸಂದರ್ಭದಲ್ಲಿ ಪಾರಾಯಣ ಮಾಡುತ್ತಾ ಸಂತೋಷಗೊಳಿಸ್ತಾ ಇದ್ದಾರೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಾವು ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ಅವಕಾಶವನ್ನು ಕಲ್ಪಿಸಿಕೊಟ್ಟಿದ್ದಾರೆ. ಇದರ ಸಾರ್ಥಕತೆಯನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಡೆದುಕೊಳ್ಳೋಣ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ನಾವು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತಿ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ ಪದ್ಮಾವತಿ ರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ. ಅತ್ಯಂತ ಉತ್ಸಾಹದಿಂದ ಆತ್ಮಾನಂ ಪುನತೆ ಸದಾ ಕೇನ ಸಹಸ್ರಧಾರೇಣ ಪಾವಮಾನ್ಯ ಪುನಂತು ರಾಜಾಪತ್ಯಂ ಪವಿತ್ರಂ ಸದಾದ್ಯಾಮಗಂ ಹಿರಣ್ಮಯಂ ತೇನ ಬ್ರಹ್ಮವಿದೋ ವಯಂ ಬೋಧಂ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ಇಂದ್ರಸ್ವನೇತೆ ಸಹಮಾ ಪುನಾತೋ ಸೋಮಸ್ವಸ್ತ್ಯ ವರುಣ ಸಮೀಚ್ಯ ಯಮೋ ರಾಜಾ ಪ್ರಮಣಾಭಿ ಪುನಾತು ಮಾ ರಾಧವೇದಾಮೋರ್ಜಯಂತ್ಯ ಪುನಾತು ಭೋದ್ಭವಸ್ವಃ ತಚ್ಛಂಯೋರಾವೃಣೀಮಹೇ गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नास्तद्विपदे सञ्जदष्पदे ॐ शान्ति शान्ति शान्तिः.
అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింట నలరు కొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింట నలరు కొమ్మ कल्पन्तां ब्रह्मकल्पं ब्रह्मादि वेदायस्तप्तवरोणादि सत्यौजाः इन्द्रो ओधिषो ओजा रुद्रो ओजदेवाः प्रियङ्गरत्रयत्तरभोजत्तर इन्द्रसवज्रो ओजते रामेरुध्य अग्निपदधर्माणस्वदित्यशानाग्निपदधर्माणस्वदेः आञ्च विषो वेदस्वाहा सूर्यस्तरस्वभिर्यतत्त्वगासजातानां मध्यमेत्याय सवित्रा प्रासवित्रा सरस्वत्या वाचा अष्टारोपे पोटामधिपरिन्द्रेणास्मे वितर्वप्रसौत्तो सवित्रा प्रासवित्रा सरस्वत्या वाचा अष्टारोपे पोटामधिपरिन्द्रेणास्मै बृहस्पतिना ब्रह्मणा वरुणेन जाताग्निना तेजसा सोमेन राज्ञा विष्णुना देवता जातसंयमं यज्ञं विष्णुमाप्रमाणि अश्वभ्यां पच्चसरस्वत्ते पच्चस्वेन्द्राय सूत्राम्ने पच्चस्व वायोपूत पवित्रेण पत्यं गोमोऽतिश्रुतः इन्द्रद्वयज्जसकः विविधङ्गयवामन्दोयवं यज्जदादाञ्जनपूर्वं वियोजा इहे हेषाङ्गणयवोजनाने वर्गितो नमा उच्चन्न जग्मः पयामरेहेतो सुभ्यां द्वादरस्वत्तेन्द्रायत्वा रुद्राम्ने युवज्जसुदापामत्यरा नमोजा दुरहदजा विपानादो वत्पते इन्द्रं कर्मस्तावतं पुत्रमेव पितराश्चराभयन्तावदन्तार्वैर्दग्धधनाभिः यत्सुरापं व्यपेवत्तदेभिः सरस्वतेत्तामकवन्नविष्णके ज्ञानप्रथमं मनस्तत्त्वाय सविता धियाः अग्नेऽञ्जोतिर्निजायाद्या भारते इत्येन मनसा वयं देवस्य सवितुस्तवे दुर्गेयाय सत्याः युक्ताय सविता देवान् दुर्गोजतो धिया दिवं जगज्योतिकरिष्टतस्यापिता प्रसोपादितान् जदेवनाविदयन्ते धियो विप्राविप्रस्य प्रगतो वेपत्यताः यहोत्रादेवजनाविदेकजन्मये देवस्यादविदपरिष्टदेः देवां ब्रह्मा पूर्वन्नमो धर्विश्लोकाय दवत्ते वधूरेः शृण्वन्तविश्व अमदत्तपुत्रा आये धामा दिव्यानि दत्तः यस्य प्रयाणमन्वर्णयत्त यस्यैवस्य महिमा नमोजत यप्पादेवानि ममेतयेतदोरजाग्देवस्य पितामहित्वना देवादविदप्रथोपयज्ञं प्रथोव यज्ञपादम्भकाय दिव्योगं सर्वकेतपोकेतन्न पुनादवाचस्पतर्वाचन्न स्वदतो मन्नो देवदवितर्यज्ञं प्रणाय देवाव्यग्सकविदग्सत्राजितं धनजिदग्स्वर्जितं विचास्तो मङ्गलसमन्त्रगायत्रेणारतं धरं मृगद्गायत्रवत्तनि स्वाहा देवश्चद्वादवितप्रादवेश्वरार्बाहुभ्यां पोष्टास्ताभ्याम् आदादेगाय चन्ददाङ्गरत्वप्रदव्या तदत्तादग्निं पोरेष्टामङ्गरत्वदाभरा श्रेष्ठोभेणच्छन्दासाङ्गरत्वद
अभ्रेरथिनार्यासत्वया वयमग्निङ्गदाके मकनेतुं तदस्ताजागते रच्छन्दादाङ्गरस्वते प्रदोर्तं वाजन्नाद्रावरिष्टामनोतं वदं दिविते जन्मा परममन्तरिक्षेतवनापि पृथिव्यामुदयो निरुते जाथा गरादाभं जपमत्मन्यामे वृषन्वतो अग्निं वरन्दमत्मयं योगे योगे तवत्तारं वाजे वाजे हवामहे तका इन्द्रामुदये ततोर्वन्नक्यावक्यामनसत्ते रुद्रस्वगानावत्यं मयो भूरेः पूर्वान्तरिक्षं वेः स्वस्तिकौ योजरभाजानि कण्वन्वोट्टादयुजातक दिव्या तदत्तादग्निम्बोरेष्टामङ्गलस्वदाभार अग्निम्बोरेष्टामङ्गलस्वदच्चमोऽग्निम्बोरेष्टामङ्गलस्वद्भारिष्यामः आन्वाक्यरुणधामङ्गमङ्गदन्वानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्राचारत्वेर्णस्या वा पृथिवी आदादन्ता आगत्य वाज्यद्वानग्गे सर्वामधोऽपितो नुते अग्निज्ञे सदत्ते महदचक्षुरानुते कषते आक्रम्य वाजन् पृथिवीमग्निमृत्यरुचात्वं भूमेवत्यायानो ब्रूहयदक्कणे मतं वयं योस्ते पृष्ठं पृथिवी सदत्तमात्मान्तरिक्षग्गे समुद्रो योनिः विद्याय चक्षुरात्वमृतष्टपदं नतः उत्तरां महते सौभागजात्मादात्तानाद्रविणोदावाजन् वयं गस्यामसमतो पृथिव्याय यङ्कन् योस्ते पृष्ठं पृथिवी सदत्तमात्मान्तरिक्षग्गे समुद्रो योनिः विद्याय चक्षुरात्वमृतष्टपदन्नतः उत्तरामहते सौभागजात्मादात्तानाद्रविणोदावाजन् अयज्ञस्यामसमतो पृथिव्या अग्निं खनन्त उपस्थे अस्याः उदक्रमेन्द्रविणोदावाजर्वाकस्तलोकगतकृतं पृथिव्याम् अदक्कणमदुपदेकमग्निङ्गसौरुहानाधिनाकामुत्तमाम् आत्वाजघर्मणादागतेन प्रतिष्ठयन्तं वानानि विश्वा कृतन्ते रत्तवजात मृगन्तं वजष्टमन्नैरपथं दृधानम् आविश्वतप्रत्यञ्जं विकर्मरक्षदावनादादज्योषेत मर्यश्रेष्मकजध्वरेण अग्निर्नाभिमते तन्वाजत्पुराणः परिवाजापतिकविरग्निर्हव्यान्यक्रमेत् तथाद्रात्राणि दाशुषे परित्वाग्ने पुरं वयं विप्रग्धीमहे ऋषध्वरेणं दिवे दिवे भेत्तारं बङ्गुरवताम् तमग्ने चक्षुरत्तमस्वत्तमस्वानत्वरि तं वनेभ्यत्तमोषधेभ्यत्तं टोडाण्ड्रपते जायजयदेः देवस्यत्वादवेद देवस्यत्वादवेदप्रातवेश्वरान्ताहुभ्यां गोष्ठास्ताभ्यां पृथिव्या तदत्तादग्निम्बोरेष्यामङ्गलस्त्वत्कानामि योदिष्पन्दं त्वाज्ञातप्रदेकमजस्रेण भानुनादेज्जातं शिवं प्रजाभ्यो हिग्गसन्तं पृथिव्या तदत्तादग्निम्बोरेष्यामङ्गलस्त्वत्कानामः अपां पृष्ठमादयोनेरग्नेस्तामुद्रमपि तपिण्वामानं वर्धमानो महावाचपुष्कारे दिवो मात्रायावरिम्ना प्रातस्व धर्मादस्तो वर्मादस्तोच्छिद्रेव गुले बुभे यजस्वते संवादातां प्रथमग्निम्बोरेष्यं संवादाताग्स्वर्विदा समेते उराधात्मना अग्निमन्तर्भारिष्यन्ते ज्योतिष्पन्दमजस्रमिते पुरीष्योदविश्वभार अथर्वात्वा प्रथमो निरामन्तदग्ने त्वामग्ने पुष्कारादद्धर्वा निरामन्तत मूर्ध्नो विद्वज्जवागताः तमुत्वादध्यङ्गिषपुत्र एद अथर्वणः ग्रहणं पुरन्दरं तमुत्वापात्यवृषाथमेदेदत्स्युहन्तावं धनञ्जयज्ञरणे रणे ईदाहो तत्सवो लोकेति कृत्वान्ततया यज्ञज्ञोकतत्वयोनो देवावीर्देवानविदायजास्यज्ञे प्रगत्यजामाने वयोदाः गोदाहो विदाने विदानस्वेदोदिवादश्चक्राः अब्धरदप्रमदर्वजत्तजगत्रं भरतुजे यज्ञो अग्निः अग्नेदत्तमहाउराधिरोजत्वदेव वीदामः
आयुः दधाति पुरस्तात् वक्षस्य अवनीयैर्जवानीयः इति आहुः पुरस्तात् हि आयुषः भुङ्क्ते मध्यतः अवनीयैर्जवानीयः इति आहुः मध्येन हि आयुषः भुङ्क्ते उत्तरार्ध इत्युत्तरार्धे अवनीयैर्जवानीयः इति आहुः उत्तमेनेत्युतमेन हि आयुषः भुङ्क्ते वैश्वदेव्यामिति वैश्वदेव्यां ऋचिसस्यमानायाम् अवेति नयति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्राजाः प्रजास्विति प्राजासु एव आयुः दधाति यज्ञेन वै देवाः सुवर्गमिति सुवहागं लोकम् आयन्ते अमन्यन्त मनुष्याः नः अन्वा भविष्यन्तीत्यनु आभविष्यन्ति इति ते संवत्सरेणेति संवत्सरेण योपयित्वा सुवर्गमिति सुवहागं लोकम् आयन्नेतं ऋषयः ऋतुग्रहैरित्यऋतुग्रहैः एव अनुप्रेति अजानन्ने यद् ऋतुग्रहा इत्यऋतुग्रहाः गृह्यन्ते सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति प्राज्ञात्यै द्वादश गृह्यन्ते द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरस्येति संवत्सरस्य प्रज्ञात्या इति प्राज्ञात्यै सः प्रथमौ गृह्येते इति सः उत्तमावित्युतमौ द्वौ द्वाविधि द्वौ द्वौ ऋतु इति उभयतो मुखमित्युभयतः मुखं ऋतुपात्रमित्युऋतुपात्रं भवति कः हि तद् वेद यतः ऋतूनां मुखं ऋतुना प्रेति इष्या इति षड् कृत्वः आह षड् वै ऋतवः ऋतून् एव प्रीणाति ऋतुभिरित्यऋतुभिः इति चतुः चतुष्पद इति चतुः पदः एव पशून् प्रीणाति द्विः पुनः ऋतुना आह द्विपद इति द्विपदः एव प्रीणाति ऋतुना प्रेति इष्या इति षट् कृत्वः आह ऋतुभिरित्यऋतुभिः इति चतुः तस्मात् चतुष्पाद इति चतुः पादः पशवः ऋतून् उपेति जीवन्ति द्विः पुनः ऋतुना आह तस्मात् द्विपाद इति द्विपादः चतुष्पद इति चतुः पदः पशून् उपेति जीवन्ति ऋतुना प्रेति इष्या इति षट् कृत्वः आह ऋतुभिरित्यऋतुभिः इति चतुः द्विः पुनः ऋतुना आह आक्रमणमित्याक्रमणम् एव तत् सेतुं यजमानः कुरुते सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति प्राज्ञात्यै न अन्यः अन्यम् अनुप्रेति पद्येत यत् अन्यः अन्यम् अनुप्रपद्येतेत्यनुप्रपद्येत ऋतुः ऋतुम् अन्विति पद्येत ऋतवः मोहुकाः स्युः प्रसिद्धमिति प्रसिद्धम् एव अध्वर्युः दक्षिणेन प्रेति पद्यते प्रसिद्धमिति प्रसिद्धं प्रतिप्रस्थातेति प्रतिप्रस्थाता उत्तरेणेत्युदुतरेण तस्मात् आदित्यः षड् मासः दक्षिणेन येति षड् उत्तरेणेत्युदुतरेण उपयाम गृहीत इत्युपयाम गृहीतः असि सगुं सर्प इति सर्पः असि अगुंहस्पत्यायेत्यगुंहः पत्याय त्वा इति आह अस्ति त्रयोदश इति त्रयः दशः मासः इति आहुः तम् एव तत् प्रीणाति सुवर्गायेति सुमहागाय वै एते लोकाय गृह्यन्ते यत् ऋतुग्रह इत्यऋतुग्रहाः ज्योतिः इन्द्राग्नि इति इन्द्र अग्नि यद् ऐन्द्राग्नमित्यै इन्द्र अग्नं ऋतुपात्रेणेत्यऋतुपात्रेण गृह्णाति ज्योतिः एव अस्मै उपरिष्टात् दधाति सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति
प्रज्ञाति ओजो भृतावित्योजः भृतौ वै एतौ देवानाम् यद् इन्द्राग्नि इति इन्द्र अग्नि यद् ऐन्द्राग्न इत्यै इन्द्र अग्नः गृह्यते ओजः एव अवेति रुन्धे वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्रजाः असौ आदित्यः शुक्रः यद् वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति तस्मात् असौ आदित्यः सर्वाः प्रजा इति प्रजाः प्रत्यङ् उदिति एति तस्मात् सर्वः एव मन्यते मां प्रति उदिति अगात् इति वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्रजाः तेजः शुक्रः यद् वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति प्रजास्विति प्रजासु एव तेजः दधाति इन्द्रः मरुद्भिरिति मरुद्भिः सांविद्येनेति सांविद्येनामाध्यन्दिने सवने वृत्रम् अहन् यद् माध्यन्दिने सवने मरुत्वतीयाः गृह्यन्ते वार्त्रघ्ना इति वार्त्रघ्नाः एव ते यजमानस्य गृह्यन्ते तस्य वृत्रं जघ्नुषः ऋतवः अमुष्यन् सह ऋतुपात्रेणेत्यऋतुपात्रेण मरुत्वतीयान् अगृह्णात् ततः वै सः ऋतून् प्रेति अजानात् यत् ऋतुपात्रेणेत्यऋतुपात्रेण मरुत्वतीयाः गृह्यन्ते ऋतूनां प्रज्ञात्या इति प्राज्ञाति वज्रं वै एतं यजमानः भ्रातृव्याय प्रेति हरति यद् मरुत्वतीयाः उदिति एव प्रथमेन यच्छति प्रेति हरति द्वितीयेन शृणुते तृतीयेन आयुधं वै एतद् यजमानः समिति कुरुते यद् मरुत्वतीयाः धनुः एव प्रथमः ज्यात् द्वितीयः इषुः तृतीयः प्रतीति एव प्रथमेन धत्ते एवीति सृजति द्वितीयेन विद्यति तृतीयेन इन्द्रः वृत्रं हत्वा परां परावतमिति परावतम् अगच्छत् अपेति अराधम् इति मन्यमानः सः हरितः अभवत् सः एतान् मरुत्वतीयान् आत्मस्मरणानित्या आत्मस्मरणान् अवश्यत् तान् प्राणमिति आत्मानं तृतीयेन आत्मस्मरणा इत्या आत्मस्मरणाः वै एते यजमानस्य गृह्यन्ते यत् मरुत्वतीयाः प्राणमिति प्राणम् एव प्रथमेन शृणुते अपानमित्यपानं द्वितीयेन आत्मानं तृतीयेन इन्द्रः वृत्रम् अहन् तं देवाः अब्रुवन् महान् वै अयम् अभूत् यः वृत्रम् अवधीत् इति तद् महेन्द्रस्येति महा इन्द्रस्य महेन्द्रत्वमिति महेन्द्र त्वं सह एतं माहेन्द्रमिति महा इन्द्रम् उद्धारमित्युद्धारम् उदिति अहरत वृत्रं हत्वा अन्यासु देवतासु अधीति यद् माहेन्द्र इति महा इन्द्रः गृह्यते उद्धारमित्युद्धारम् एव तं यजमानः उदिति हरते अन्यासु प्रजास्विति प्रजासु अधीति शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति यजमानदेवत्य इति यजमानदेवत्यः वै माहेन्द्र इति महा इन्द्रः तेजः शुक्रः यद् माहेन्द्रमिति महा इन्द्रं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति यजमाने एव तेजः दधाति अदितिः पुत्रकामेति पुत्रकामा साध्येभ्यः देवेभ्यः
ब्रह्मोदनमिति ब्रह्मोदनम् अपचत् तस्यै उच्छेषणमित्युतो शेषणम् अदधुः तत् प्रेति आश्नात् सारेतः अधत्ता तस्यै चत्वारः आदित्याः अजायन्ता सा द्वितीयम् अपचत् सा अमन्यता उच्छेषणादित्यतो शेषणात् मे इमे अज्ञता यद् अग्रे प्रादिश्यामीति प्राशिष्यामि इतः मे वसीयागुंसः जनिष्यन्ते इति सा अग्रे प्रेति आश्नात् सारेतः अधत्ता तस्यै व्यर्थमिति विरुद्धम् आण्डम् अजायता सा आदित्येभ्यः एव तृतीयम् अपचत् भोगाय मे इदं श्रान्तम् अस्तु इति ते अब्रुवन् परं वृणामहे यः अतः जायाते अस्माकं सहायकः असत् यः अस्य प्रजायामिति प्राजाया अमृध्यातये अस्माकं भोगाय भवात् इति ततः विवस्वान् आदित्यः अजायता तस्या वै इयं प्रजेति प्राजा यत् मनुष्याः तासु एकः एव वृद्धः यः यजते सः देवानां भोगाय भवति देवाः वै यज्ञात् रुद्रम् अन्तः आयन् सः आदित्यान् अन्वाक्रमतेत्यनु आक्रमताते द्विदेवत्यानिति द्विदेवत्यान् प्रेति अवद्यन्ता तान् न प्रतिप्रेति अयच्छन् तस्मात् अपीति वध्यं प्रपन्नमिति प्रापन्नं न प्रतिप्रेति यच्छन्ति तस्मात् द्विदेवत्येभ्य इति द्विदेवत्येभ्यः आदित्यः निरति गृह्यते यत् उच्छेषणादित्युतो शेषणात् अजायन्ता तस्मात् उच्छेषणादित्युतो शेषणात् गृह्यते तिसृभिरिति तिसृभिः ऋग्भिरित्यृग्भिः गृह्णाति माता पिता पुत्रः तत् एव तत् मिथुनम् उल्बं गर्भः जरायु तत् एव तत् मिथुनं पशवः वै एते यत् आदित्यः ऊर्गदधे दध्ना मध्यतः श्रीणाति ऊर्जम् एव पशूनां मध्यतः दधाति सदातङ्केनेति सदा आतङ्केन मेध्यत्वायेति मेध्यात्वाय तस्मात् आमापक्वं दुहे पशवः वै एते यद् आदित्यः परिसृच्येति परिसृत्य गृह्णाति प्रतिरुध्येति प्रतिरुध्य एव अस्मै पशून् गृह्णाति पशवः वै एते यत् आदित्यः एषः रुद्रः यत् अग्निः परिसृच्येति परिसृत्य गृह्णाति रुद्रात् एव पशून् अन्तः दधाति एषः वै विवस्वान् आदित्यः यद् उपागुंसु सवन इत्युपागुंसु सवनः सः एतम् एव सोमपीठमिति सोमपीठं परिदेशये येति तृतीयसवनादिति तृतीयसवनात् विवस्वान् आदित्य एषः ते सोमपीठ इति सोमपीठः इति आह विवस्वन्तम् एव आदित्यं सोमपीठेनेति सोमपीठेन समिति अर्थयति या दिव्या वृष्टिः दया त्वा आश्रीणामि इति वृष्टिकामस्येति वृष्टिकामस्य श्रीणीयात् वृष्टिम् एव वेति रुन्धे यदि ताजक प्रस्कन्दे दिति प्रास्कन्दे एत वर्षुकः वर्जन्यः स्यात् यदि चिरम् अवर्षुकः न साधयति असन्नात् हि प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते न अन्विति वषट् करोति यत् अनुवषट् कुर्यादित्यनो वषट् कुर्यात् रुद्रं प्रजा इति प्राजाः अन्वसृजेदित्यनो अवसृजेत् न हुत्वा अन्विति ईक्षेत यत् अन्वीक्षेतेत्यनु ईक्षेत चक्षुः अस्य प्रमायुगमिति प्रामायुगं स्यात् तस्मात्
न अन्वीक्षयित्यनु ईक्ष्यः अन्तर्यामपात्रेणेत्यन्तर्यामपात्रेण सावित्रम् आग्रयणात् गृह्णाति प्रजापतिरिति प्रजापतिः मयि एषः यद् आग्रयणः प्रजानामिति प्राजानां प्रजननायेति प्राजननायान साधयति असन्नातिः प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते नान्विति वषट् करोति यद् अनुवषट् कुर्यादित्यनुवषट् कुर्यात् रुद्रम् प्रजा इति प्राजाः अन्ववसरेदित्यनो अवसरेत् एषः वै गायत्रः देवानां यत् सविता एषा गायत्र्यै लोके गृह्यते यद् आग्रयणः यद् अन्तर्यामपात्रेणेत्यन्तर्यामपात्रेण सावित्रम् आग्रयणात् गृह्णाति स्वात् एव येन योनेः निवृत्ति गृह्णाति विश्वे रोचनो रोचमान शोभनः शोभमानः कल्याणः చెరు
నెలకుంతలికి సాలుకొని ఇద్దరికి జంట తగును. देवाः तदीयं सवनं न उदिति अयच्छन्नेते सवितारं प्रातःसवनभागमिति प्रातःसवनभागं सन्तं तृतीयसवनमिति तृतीयसवनम् अभिपरीति अनयन् ततः वै ते तृतीयं सवनम् उदिति अयच्छन् यत् तृतीयसवन इति तृतीयसवने सावित्रः गृह्यते तृतीयस्य सवनस्य उद्यत्या इत्युतो यत्यै सवितृपात्रेणेति सवितृपात्रेण वैश्वदेवमिति वैश्वदेवं कलशात् गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्रजाः वैश्वदेव इति वैश्वदेवः कलशः सविता प्रसवानामिति प्रसवानाम् ईशे यत् सवितृपात्रेणेति सवितृपात्रेण वैश्वदेवमिति वैश्वदेवं कलशात् गृह्णाति सवितृप्रसूत इति सवितृप्रसूतः एव अस्मै प्रजा इति प्रजाः प्रेति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి
మీనాక్షికి నీ మీన రాశి కలికి బొమ్మ విండ్లు గల కాంతకును ధనురాశి మెలయో మీనాక్షికి నీ మీన రాశి కులుకు కుచ కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులారాశి కిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి ఆముకొను నొరపుల మెరయు అతివకు వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి